इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि झा। आदौ मुख्याः वार्ताः। अद्य प्रधानमन्त्री मोदी एकता दिवसमुपलक्ष्य आयोज्यमाने विशेष समारोहे उपस्थितः आसीत्। सममेव प्रधानमन्त्री मोदी अद्य केवडिया स्थिते स्टैच्यू ऑफ यूनिटी इति प्रतिमायां पुष्पाञ्जलिमपि समर्पितवान्। अद्य अशेषे हि देशे दीपावलिः पर्व हर्षोल्लासेन आयोज्यते। उत्सवोऽयम् असत्यस्योपरि सत्यस्य जयस्य प्रतीकमस्ति। रक्षामन्त्री राजनाथ सिंहः अवदत् यत् भारत चीन देशयोः मतभिन्नतां समापयितुं कूटनीतिक सैन्यस्तरयोः वार्तालापः प्रचलितः अस्ति इति। देशे दीर्घकालं यावत् यूएस आर्थिकं वाणिज्यिकं वित्तीयं च प्रतिबन्धं समापयितुं आह्वानितं संयुक्त राष्ट्रसंघस्य क्यूबा देशस्य प्रस्तावाय भारतं स्वसमर्थनं प्रादात्। अपि च क्रीडावार्तासु चैम्पियनशिप्स मल्लयुद्धे भारतस्य मानसी अहलावत इत्येषा अल्बेनिया देशस्य तिराना नगरे विश्व वरिष्ठ मल्लयुद्ध क्रीडायां महिलानाम् ऊनपञ्चाशत् भारस्य श्रेण्यां कांस्य पदकं प्राप्तवती। अथ वार्ताः विशदीकृत्य। सर्वेभ्यः देशवासिभ्यः दीपावली पर्वणः हार्दाः शुभकामनाः। देशस्य एकता स्थापकस्य लौह पुरुषस्य सरदार वल्लभ भाई पटेल वर्यस्य अद्य जयन्ती अस्ति। दिनमिदं देशः राष्ट्रियैकता दिवसत्वेन परिपालयति। सरदार वल्लभ भाई पटेलः भारतस्य अखण्डता निर्माणे महत्वपूर्णां भूमिकां निभालितवान्। सरदार वल्लभ भाई पटेलः तादृशः गणमान्यो जनः यः दूरदर्शितायाः इच्छाशक्ति बलेन भारतस्य एकीकरणे महत्वपूर्णां भूमिकां निभालितवान्। सरदार पटेलस्य सार्धैकशततमीं जयन्तीम् उपलक्ष्य देशे अनेके कार्यक्रमाः आयोज्यमानाः सन्ति। एतस्मिन्नेव क्रमे अद्य प्रधानमन्त्री मोदी एकता दिवसमुपलक्ष्य आयोज्यमाने विशेष समारोहे उपस्थितः आसीत्। सममेव प्रधानमन्त्री मोदी अद्य केवडिया स्थिते स्टैच्यू ऑफ यूनिटी इति प्रतिमायां पुष्पाञ्जलिमपि समर्पितवान्। प्रधानमन्त्री नरेन्द्र मोदी एकतायाः भावनायां बलम् अयच्छत्। अथ च देशवासिभ्यः अनुरोधम् अकरोत् यत् ये राष्ट्रियैकतां भङ्गयितुं प्रयतन्ते ततः सावधानेन भाव्यम्। सः अद्य लौह पुरुष सरदार वल्लभ भाई पटेलस्य जन्म दिवसमालक्ष्य गुजरातस्य केवडिया नगरे राष्ट्रिय एकता दिवसं सम्बोधयन् आसीत्। प्रधानमन्त्रिणा प्रोक्तं यत् अग्रिम 25 वर्षेषु विकसित भारतस्य लक्ष्यं प्राप्तुं राष्ट्रिय एकता अतीव महत्वपूर्णम् अस्ति। हमने वन नेशन वन टैक्स सिस्टम जीएसटी बनाया। वन नेशन वन पावर ग्रिड से देश के पावर सेक्टर को मजबूत किया। हमने वन नेशन वन राशन कार्ड से गरीबों को मिलने वाली सुविधाओं को एक साथ जोड़ दिया। हमने आयुष्मान भारत के रूप में वन नेशन वन हेल्थ इंश्योरेंस की सुविधा देश के जन जन को दी है। हमारे इन प्रयासों के तहत ही अब हम वन नेशन वन इलेक्शन पर काम कर रहे हैं। अद्य अशेषे हि देशे दीपावलिः पर्व हर्षोल्लासेन आयोज्यते। उत्सवोऽयम् असत्यस्योपरि सत्यस्य जयस्य प्रतीकमस्ति। चित्तापकर्षक दीपेभ्यः विद्युदलङ्कारैश्च मन्दिराणि गृहाणि च शोभयन्ति। अयोध्यानगरे स्थिते श्रीराम मन्दिरे आयोज्यमानं दीपावली पर्व अवलम्ब्य प्रधानमन्त्री नरेन्द्र मोदी स्वीये सामाजिक अन्तर्जालीय पटले एक्स इत्यत्र अलिखत् यत् अलौकिक अयोध्या मर्यादा पुरुषोत्तमस्य भगवतः श्रीरामस्य तदीये भव्य मन्दिरे प्रतिष्ठापनानन्तरम् एषा प्रथमा दीपावलिः अस्ति। अयोध्यानगरे श्रीरामस्य बालस्वरूपस्य मन्दिरस्य एषा अनुपमा छविः सर्वान् अपि अभिभूतान्
करोति। 50 वर्षाणाम् अनन्तरम् एतत् पवित्रं क्षणं रामभक्तानां बलिदान पुरस्सरं सतत त्याग तत्परतायाः अनन्तरं सम्प्राप्तमस्ति। अस्माकं सौभाग्यम् एतत् यत् सर्वे अपि वयम् एतस्य ऐतिहासिक अवसरस्य साक्षित्वेन स्मः। अहं सविश्वासं कथयामि यत् प्रभोः श्रीरामस्य जीवनं तदीयादर्शाः च विकसित भारतस्य संकल्पसिद्धौ देशवासिभ्यः प्रेरणापुञ्जत्वेन भविष्यन्ति। जय श्रीराम। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। रक्षामन्त्री राजनाथ सिंहः अवदत् यत् भारत चीन देशयोः मतभिन्नतां समापयितुं कूटनीतिक सैन्य स्तरयोः वार्तालापः प्रचलितः अस्ति इति। वास्तविक नियन्त्रण रेखायाः पार्श्वे कानिचन क्षेत्राणि LAC इत्यत्र सन्ति। वार्तायाः परिणामेन समानस्य परस्परस्य सुरक्षायाः च आधारेण विस्तृता सर्वसम्मतिः विकसिता। अद्य तवांग नगरे सरदार वल्लभभाई पटेलस्य प्रतिमायाः मेजर रालेंगनु बाबू खाटिंग इत्यस्य म्यूजियम ऑफ वेलर इत्यस्य च उद्घाटनानन्तरं सः एतत् उक्तवान्। श्री सिंहः अवदत् यत् तवांग नगरे सरदार पटेल वर्यस्य प्रतिमा जनान् प्रेरयति। सः अवदत् यत् राष्ट्रस्य समग्रः विकासः तदा एव सम्भवः यदा पूर्वोत्तरप्रदेशः समृद्धः भवति। राष्ट्रपतिः द्रौपदी मुर्मुः उपराष्ट्रपतिः जगदीप धनखडः च अद्य सरदार वल्लभभाई पटेलस्य जयन्त्यवसरे नवदिल्ल्यां पटेल चौक स्थिते प्रतिमायां पुष्प श्रद्धाञ्जलिं समर्पितवन्तौ। राष्ट्रपतिः मुर्मुः अवोचत् यत् सरदार पटेलः महान् देशभक्तः उत्तम राष्ट्रनिर्माता च आसीत्। उपराष्ट्रपतिः जगदीप धनखडः अवादीत् यत् सरदार पटेलः भारतस्य जनान् सद्भावं विशिष्टतां राष्ट्रगौरवं च प्रवर्धयितुं सत्प्रेरयति इति। देशे दीर्घकालं यावत् US आर्थिकं वाणिज्यिकं वित्तीयं च प्रतिबन्धं समापयितुम् आह्वानितं संयुक्त राष्ट्रसंघस्य क्यूबा देशस्य प्रस्तावाय भारतं स्वसमर्थनं प्रादात्। सद्यः एव चर्चायाः समये संयुक्त राष्ट्रसंघस्य भारतस्य प्रथम सचिव्या स्नेहा दुबे इत्येतया क्यूबा देशस्य अर्थव्यवस्थायाः जनानां च उपरि प्रतिबन्धस्य हानिकार प्रभावाः उक्ताः। सा अवोचत् बहुपक्षवाद प्रतिबद्धतायाः विश्वस्य बृहत्तमस्य लोकतन्त्रस्य रूपेण बाह्य प्रभावयुक्तानां देशीय नियमानाम् असन्दिग्धरूपेण निराकरणे भारतम् अस्य सभायाः पक्षे वर्तते इति। संयुक्त राष्ट्रसंघस्य सामान्य सभायाम् आयोजिते मतदाने 87% देशाः अस्य प्रस्तावाय समर्थनं कृतवन्तः। केवलम् अमेरिका इस्राएल च अस्य विरोधम् अकुर्वन्। केन्द्रीय गृहमन्त्री अमित शाहः अद्य बोटांग नगरे स्थितस्य सलंगपुरस्य प्रसिद्धस्य कष्ठाभञ्जन हनुमानजी देवालयस्य श्री गोपालानंद स्वामी यात्रिक भवनस्य उद्घाटनम् अकरोत्। 200 कोटि रूप्यकाणां व्ययेन निर्मितं नूतनम् अतिथिगृहं सर्वैः अत्याधुनिक सुविधाभिः सुसज्जितं भविष्यति। 100 प्रकोष्ठाः च भविष्यन्ति। राष्ट्रिय सुरक्षा परामर्शकः अजित डोवेल अमेरिका देशस्य राष्ट्रिय सुरक्षा परामर्शकः जेन सुलिवन इत्यनेन सह दूरभाषद्वारा वार्तालापम् अकरोत्। द्वौ नेतारौ क्षेत्रीय सुरक्षायाः विकासविषये चर्चां कृतवन्तौ, येन भारत पैसिफिक प्रदेशे वैश्विकरूपेण च स्थिरीकरणाय इतोऽपि प्रयत्नस्य आवश्यकता वर्तते। चैम्पियनशिप्स मल्लयुद्धे भारतस्य मानसी अहलावत इत्येषा अल्बेनिया देशस्य तिराना नगरे विश्व वरिष्ठ मल्लयुद्ध क्रीडायां महिलानां 49 भारस्य श्रेण्यां कांस्य पदकं प्राप्तवती। गतरात्रौ कांस्य पदके स्पर्धायां मानसी कैनाडा देशस्य लॉरेंस ब्यूरेगार्ड्स इत्येनं 5 अंकैः पराजयत्। जापान देशस्य रियास्को
किन्जो सुवर्णपदकं प्राप्तवान्। मंगोलिया देशस्य सेरेन्चिन सुखी रजतपदकं प्राप्नोत्। इति वार्ताः।